तदर्थं बहुशः प्रयत्नः करणीयः भवति। एतस्मिन्नेव समये उडुपि महानगरे आचार्यमध्वैः मध्वगुरुभिः अत्र कृष्णः अनुग्रहकारकत्वेन अत्र आगतः, तत्र गुरुभिः प्रतिष्ठितः वर्तते। तादृशक्षेत्रे उडुपि महानगरे एतादृशः विशिष्टः कार्यक्रमः आयोजितः वर्तते। महान् सन्तोषस्य वदति। अखिल भारतीय प्राच्यविद्यापरिषद् द्वारा आयोजितेऽस्मिन् कार्यक्रमे नैके पण्डिताः भारतस्य विविधस्थलात् आगतवन्तः सन्ति। तत्र कार्यक्रमेषु बहुविधः कार्यक्रमः वर्तते। अत्र वाक्यार्थगोष्ठी प्रचलति अस्ति। तादृशगोष्ठौ ज्योतिषशास्त्रे तथा न्यायशास्त्रे तथा अन्यान्यशास्त्रेषु वाक्यार्थः प्रचलिष्यति। तादृशवाक्यार्थ सन्दर्भे ये विद्यार्थिनः आगतवन्तः सन्ति तेषाम् अवश्यं प्रोत्साहः अपि दातव्यः भवति। तेषाम् आदरः अवश्यम् अत्र सम्पादनीयः भवति। तदर्थं विद्यार्थिनाम् आकर्षणे यत् कार्यं करणीयं तदपि अवश्यम् अस्माभिः कर्तव्यं भवति इत्यत्र न संशयः। अतः अन्यान्यसंस्थासु एतादृशकार्यक्रमस्य प्रोत्साहार्थं यः आयोजितः वर्तते तादृशकार्यक्रमे भागं वोढुं महान् सन्तोषस्य वदति। अत्र नैके पण्डिताः नैके छात्राश्च भागं वहन्तः सन्ति। तेषां सर्वेषामपि भगवतः अनुग्रहः सदा भवति इति कृत्वा एतादृश सभा प्रचलति इति कृत्वा शुभवचनानि सम्मानानि च इदानीं कुर्वन्ति तान् प्रार्थये अनुगृह्णन्तु। व्यासाय भवनाचार्य श्रीशाय बलराशाय परत्याय शत्रविद्याय मध्वाय च नमो नमः। मया बहुगोष्ठी संदर्शनं कर्तव्यमिति संकल्पः कृतः। अतः राजाङ्गणमध्ये भगवद्गीता गोष्ठी तत्र उद्घाटनं कृत्वा तत्र भण्डारकेरेमठे अपि गोष्ठी भागं भूत्वा तदनन्तरं राघवेन्द्रमठे अपि गोष्ठी सन्दर्शनं कर्तव्यमिति उद्देशेन अत्र आगत्य किञ्चित् कालपर्यन्तं स्थातुम् उत्सुकः। अत्र भण्डारकेरेमठे शास्त्रीयविद्वद्गोष्ठी या प्रचलति एतत्तु 800 वर्षात् पूर्वं श्रीमध्वाचार्याः एतस्मिन्नेव प्रदेशे तत्र वाक्यार्थादिकं कृतवन्तः। बुद्धिसागर वादिस्तूपः इत्यादि महापण्डिताः अत्र श्रीमध्वाचार्यैः साकं गोष्ठीं कृतवन्तः इति इतिहासः वर्तते। अस्मिन्नेव स्थले अर्जुनप्रेक्षाचार्याः अत्र मध्वाचार्याणां गुरवः अत्र स्थिताः आसन्। अतः एतादृश ऐतिहासिकस्थले इदानीम् इदं प्रथमतया दक्षिण उत्तरभारतीय समग्रभारतीय विद्वांसः मिलित्वा वाक्यार्थविचारे प्रवृत्तिं कुर्वन्ति इति एतत् इतिहासस्य पुनस्मरणं कारयति इति वयं भावयामः। आचार्याणां समये यादृशी परिस्थितिः आसीत्, याः सन्निवेशः आसीत् स एव सन्निवेशः पुनः प्रत्यक्षतः अत्र भवति इति महान् सन्तोषः सञ्जातः। इदानीमेव ज्योतिष्यविषये चर्चा समाप्ता इति श्रुतम्। एवमेव न्यायशास्त्रविषये पुनः प्रचलति इति। एतादृश वाक्यार्थगोष्ठ्या वादे जायते तत्त्वबोधः। अतः तत्त्वबोधस्य
पुनः परिस्फुरणं भवति। अतः एतादृशा वादकथा अत्यन्तम् आवश्यकी इति अस्माकं भावना वर्तते। सामान्यतः यत् अस्माभिः सम्यक् ज्ञातम् इति भावना भवति, विचारे कृते तस्य ज्ञानमेव न भवति। उदाहरणार्थं कालः इति एकं द्रव्यं वर्तते। यदि कालस्वरूपनिर्णयार्थं प्रयत्नः क्रियते, कालस्य मूलद्रव्यं किम् इति निर्धारणं कर्तुं न शक्यते। अस्माभिः यत् प्रकृतिः इति उच्यते, परन्तु तदपि तस्य मूलमपि पुनः अन्वेषणीयं वर्तते। अन्तिमतया कालस्य स्वरूपनिर्णयः एव न शक्यः इति भावना भवति। एवं पुण्यपापविषये अपि अस्माभिः सर्वैः पुण्यपापविषये व्यवहारः क्रियते, परन्तु पुण्यपापस्वरूपं कथं वर्तते, तस्य भागः कियत् वर्तते, कलर् कियत् वर्तते, किं स्वरूपम् इत्यादि विचारे कृते वर्तते। तदुपरि अपि पुनः विचारः प्रवर्तते। अतः मया इति उच्यते, यः कोऽपि आचार्यैः उक्तम् एकमपि वस्तु सम्यक् ज्ञातुं न शक्यते। सम्पूर्णतया विना सर्वज्ञतां नरः। अतः सर्वज्ञतां विना एकां धूरिमपि सम्यक् ज्ञातुं न शक्यते। अतः यावत् अधिकः विचारगोष्ठी भवति, तावत् स्पष्टता आगच्छति तद्वदेव। अतः यदि विद्वद्भिः तत्र चर्चा भवति, अधिकविषयः लभ्यते। पामरैः यदि चर्चा भवति, अधिकविषयः लभ्यते। अतः अस्माकम् अभिप्रायः, विद्वांसः सर्वदा चर्चामग्नाः भवेयुः, विमर्शविचारगोष्ठी बन्धः भवेयुः। तेन वादे जायते तत्त्वबोधः, परिस्फुटः बोधः भवति इति अस्माकम् आशयः। एतद्दृष्ट्या न्यायशास्त्रमपि गोष्ठ्यर्थं तत् निरवधिकं। यावत् चर्चा क्रियते तावत् पुनः संशयः एव तत्र वर्धते, अप्रतिष्ठानम्। अतः तर्केण किमपि निर्णेतुं न शक्यते। कुतः तर्केण सर्वमपि निर्णेतुं शक्यते, साधयितुं शक्यते। अतः ज्ञानं निरवधिकम्। अत एव शास्त्रेषु उच्यते, इदानीमपि चतुर्मुखब्रह्मादयः तत्त्वनिर्णयकथां कुर्वन्तः सन्ति। अतः तत्त्वनिर्णयकथा निरवधिका वर्तते। तादृशकथा एतादृशस्थलेषु इदानीं पुनः प्रारब्धा इति महान् सन्तोषः। एतादृशी कथा अस्मिन्नेव दिने न भवेत्, निरन्तरतया प्रतिवर्षं वा तदा वादकथा भवितव्या। ज्ञानवृद्धिः भवेत्, प्राच्यविद्यायाः संरक्षणमपि भवेत्। एतद्दृष्ट्या यं वादकथा अत्यन्तं योग्या वर्तते अस्माकम् आशयः। तदर्थं वयं भण्डारीकरेस्वामिनाम् अभिनन्दनमपि कुर्मः। एवं सुब्रह्मण्यस्वामिनामपि अभिनन्दनं कुर्मः। सुब्रह्मण्यक्षेत्रं पण्डितानां मूलस्थानं। तत्र सुब्रह्मण्य इति नामधेयस्यैव कारणं तत्र ब्राह्मण्यं विशेषरूपेण वर्तते। बहवः पण्डिताः आसन्, अतः स्वामिनः अत्र आगताः। भण्डारीकरेस्वामिनः ज्ञानभण्डारः वर्तते। अस्माकं सहपाठिनः विद्यामान्यतीर्थः गुरूणां सकाशे भण्डारीकरेस्वामिनः वयं च साकम् अध्ययनं कृतवन्तः। तर्कशास्त्रं, व्याकरणशास्त्रं, वेदान्तशास्त्रं सर्वमपि। अतः एतत्स्थलं उभावपि विदुषाम् अत्यन्तं प्रोत्साहः पोषकं च वर्तते। तेषां सन्निधाने एतादृशी कथा सम्यक् प्रचलतु। पुनः तु विदुषां इदं तु वादकथा, न तु जल्पकथा, न तु उत्पन्नकथा। अतः वादकथया पुनः तत्त्वबोधः वर्तते। तादृशवादकथा निर्विघ्नतया सम्यक् प्रचलतु इति वयम् आशास्य शुभं व्याहरामः।
पर्यायकृत्तिके मठाधीश्वराः अर्हणां विदधते इदानीं। सुब्रह्मण्य मठाधीशानां सम्माननं पर्यायमठपक्षतः श्रीचरणाः विदधते इदानीं। कोटमने रामचन्द्रभट्टमहोदयः विद्यामानतीर्थानां प्रशिष्याः इति महत्गौरवं विद्यामानतीर्थानां शिष्याः वेङ्कण्णाचार्येण शिष्याः रामचन्द्रभट्टमहोदयः कोराडसुब्रह्मण्यमहोदयः अस्माकं विद्वत्परिषत्पक्षतः स्वीकुर्वन्तु। काशीनाथनिर्माणे काशीनाथाचार्य वंशीकृष्णधरपाठिनः मैसूरु दत्तपीठ आस्थानविद्वांसः इति च न वक्तव्यम्। सुब्रह्मण्यं महोदयः हैदराबादतः समायातः वैयाकरणः गोडासुब्रह्मण्यशास्त्रिणां विश्वकौरः तिरुपतितः समायातः सम्पत्कुमाराचार्यः नैयायिकः नरसिंहमूर्तिमहोदयः शृङ्गगिरेः समायातः नरसिंहमूर्तिमहोदयः अस्माकं सतीर्थ्यः रामलालमहोदयः तिरुपतितः समायातः नैयायिकः जयपुरात् समायातः प्रोफेसर् रामकुमार शर्मा जयपुरात् समायातः विष्णुकान्तपाण्डेमहोदयः एवं चेन्नैतः आगताः महेश्वरं नम्बूदिरीमहोदयः मीमांसकाः श्लेषः शास्त्रीमहोदयः पय्यनूर्तः समायातः अग्निहोत्रिणः वैयाकरणः कृष्णनम्बूदिरीमहोदयः क्यालिकट् पय्यनूर्तः समायातः अग्निहोत्रिणः वैयाकरणः शृङ्गगिरितः समायातः गणेशेश्वरभट्टवर्याः अद्वैतवेदान्तैकदर्शनाः अनन्तरम् अस्माकं प्रियाः विष्णुपद महापात्रमहोदयः नवदेहलीतः समायातः अन्य सर्वे छात्राः मम विषयः सत्प्रतिपक्षशतकोटिः अत्र वदन्ति कल्पानुसारेण सत्प्रतिपक्षसामान्यलक्षणम् एवमस्ति। पक्षतावच्छेदकवैशिष्ट्य अवगाहित्वाभावः विरोधविषयता प्रयुक्तः तद्रूपावच्छिन्नान्यत्वे सति यद्रूपावच्छिन्नविषयकनिश्चयः भवितोऽत्र अविद्यसामान्ये विरोधविषयता प्रयुक्तः साधिधर्मिक साधतावच्छेदकविषयस्य अवगाहित्वाभावः
तद्रूपावच्छिन्नान्यत्वे सति यद्रूपावच्छिन्नविषयकनिश्चयः अभिहितोऽत्र अनुमितित्वं व्यापकः पक्षधर्मिकसाध्यवैशिष्ट्यावगाहित्वाभावः विरोधविषयिता प्रयुक्तः तद्रूपावच्छिन्नत्वे सति यद्रूपावच्छिन्ननिश्चयः अभिहितोऽत्र अनुमितिसामान्ये पक्षधर्मिकसाध्यवैशिष्ट्याव यद्रूपावच्छिन्ननिश्चय अभिहितोऽत्र अनुमितिसामान्ये पक्षधर्मिकसाध्यवैशिष्ट्यावगाहित्वाभावः विरोधविषयिता प्रयुक्तः तद्रूपावच्छिन्नविषयित्वावच्छिन्न अनुमितिनिष्ठजन्यतानुरूपितजनकतावच्छेदिका यद्रूपावच्छिन्ननिरूपकताकविषयिता तद्रूपवत्वम् इति लक्षणमस्ति। इदानीम् अस्य लक्षणस्य वन्यभावो व्याप्यो व्याप्य उभयवत्रते अतिव्याप्तिः। यतः इदानीम् अस्य ज्ञानस्य नाम वन्यभावो व्याप्य उभयवत्रतविषयकज्ञानस्य वन्यभावविषयकत्वात् अनुमितिप्रतिबन्धकत्वमस्ति अस्य ज्ञानस्य। एवं वन्यभावो व्याप्य वन्यभावधृतविषयकत्वात् एवञ्च वन्यभावो व्याप्यहृतविषयकत्वात् अस्य ज्ञानस्य अनुमितिप्रतिबन्धकविरोध्यनुमितिजनकत्वमपि वर्तते। एवञ्च वन्यभावो व्याप्येव धृतविषयकत्वात् प्रतिबन्धकत्वं नास्ति, अनुमितिप्रतिबन्धकविरोध्यनुमितिजनकत्वं वर्तते अस्य ज्ञानस्य। अनुमितिप्रतिबन्धकत्वं एवं तद्भावव्याप्यवत्तनिश्चयः मध्ये प्रतिबन्धकत्वम् अनुमितिप्रतिबन्धकज्ञानं हरदः वन्यभावव्याप्यवान् इत्याकाशज्ञानं तज्जनकत्वं वन्यभावव्याप्यो धृतविषयकज्ञानस्य वर्तते। एवञ्च सत्युक्तविशेषधर्म उभयं वन्यभावव्याप्यो धृते वर्तते अतिव्याप्तिः। तादृश अतिव्याप्तिवारणाय इदानीं यद्रूपावच्छिन्ने विशिष्टान्तरघटितत्वं निवेशनीयम्। एवञ्च अत्र विशिष्टान्तरघटितत्वं नाम स्वावच्छिन्न अविषयकप्रतीविषयितावच्छेदक विषयिता निरूपकतावच्छेदकम् अथ च प्रकृत अनुमितित्वव्यापक प्रतिबद्धता निरूपित प्रतिबन्धकता अनतिरिक्तवृत्तिविषयिता निरूपकतावच्छेदकं यद्रूपं तद्रूपावच्छिन्न विषयित्व अप्रयोज्य स्वविषयिता प्रयोज्य पक्षधर्मिकसाध्यवैशिष्ट्य अवगाहित्वा भावाधिकरणताकत्वं यद्रूपावच्छिन्ने निवेश्यते। एवं निवेश्यते चेत् इदानीम् अत्र वन्यभावो व्याप्य उभयोर्धृते अतिव्याप्तिर्वार्यते। यतः स्वपदेन वन्यभावो व्याप्य उभयव दत्तं स्वीकर्तव्यम्। एवञ्च विशिष्टान्तरविषयिता नाम केवल वन्यभावधृतविषयिता प्रयोज्यत्वमिदानीं स्वविषयिता प्रयोज्य पक्षधर्मिकसाध्यवैशिष्ट्य अवगाहित्वा भावाधिकरणतायां वर्तते। विशिष्टान्तरविषयित्व अप्रयोज्यत्वं नास्ति इति कृत्वा अतिव्याप्तिर्नास्ति। एवम् उच्यते चेत् तर्हि असम्भवः लक्षणं कुत्रापि समन्वयः न भवति। इदानीं लक्षणस्य कुत्रापि समन्वयः न भवति इदानीं। यतः इदानीं स्वपदेन वन्यभावव्याप्येव धृतत्वं लक्ष्यं स्वपदेन वन्यभावव्याप्येव धृतत्वं स्वीकर्तव्यम्। एवञ्च विशिष्टान्तरविषयिता नाम एवञ्च इदानीं विशिष्टान्तरविषयिता नाम सत्प्रतिपक्षघटकविषयता नाम हृदविषयता वन्यविषयता स्वीकर्तव्या। एवञ्च विशिष्टान्तरविषयिता हृदविषयिता तत् प्रयोज्यत्वमेव स्वविषयिता प्रयोज्य पक्षधर्मिकसाध्यवैशिष्ट्य अवगाहित्वा भावाधिकरणतायाम् अस्ति। एवञ्च स्वविषयिता प्रयोज्य अभावाधिकरणतायाम् एवम् अस्ति। तदर्थं चेत् इदानीं स्वनिष्ठप्रतिबन्धकतावच्छेदकधर्मस्य स्व अनन्तरोत्पन्नप्रतिबद्धतावच्छेदकधर्माभावप्रयोजकत्वम् इति नियमः अस्ति। अत्र स्वनिष्ठप्रतिबन्धकतावच्छेदकधर्मः नाम अवच्छेदकत्वं स्वरूपसम्बन्धरूप अवच्छेदकत्वम्। एवञ्च स्वविषयिता प्रयोज्य अभावादिकरणताय विशिष्टान्तरविषयिता प्रयोजत्वमेव वर्तते। विशिष्टान्तरविषयित्व अप्रयोजत्वं नास्ति इति कृत्वा असम्भवः। अतः तद्वारणाय इदानीं विशिष्टान्तरविषयितायां यद्रूपावच्छिन्नविषयकनिष्ठया अविवहितोत्तर अनुमितित्वं व्यापक पक्षधर्मिकसाध्यवैशिष्ट्यावगाहित्वाभावः विरोधिविषयिता प्रयुक्तः तद्रूपावच्छिन्नत्वं निवेशनीयं विशिष्टान्तरविषयितायाम्। एवं निवेशते चेत् इदानीम् असम्भवः नास्ति। यतः यद्रूपपदेन इदानीं तदत्वं स्वीकर्तव्यम्।
यदि हृदत्वं स्वीक्रियते इति चेत् हृदत्वावच्छिन्न विषयकनिश्चय अविहितोत्तर अनुमितौ इदानीं पक्षधर्मिकसाध्यवैशिष्ट्य अवगाहित्वमेव वर्तते पक्षधर्मिकसाध्यवैशिष्ट्य अवगाहित्वाभावः नास्ति इति कृत्वा एवञ्च इदानीं अनुमितिर्नाम हृदः वन्यमः इत्याकारकमितिः एवञ्च केवलं हृदः इत्याकारक ज्ञानानन्तरमपि हृदः वन्यमः इत्याकारकमितिर्भवति तादृश अनुमितौ अनधिकृत एवं इदानीम् औच्छेदकं नैव कृतं यद्विषयकनिश्चयानन्तरम् उत्पन्न अनुमितो अथवा निश्चय अविहितोत्तर अनुमितिर्नाम हृदः वन्यमानित्याकारक अनुमितिः तादृश अनुमितौ पक्षधर्मिकसाध्यवैशिष्ट्य अवगाहित्वमेव वर्तते तद्भावः नास्ति इति कृत्वा तद्रूपावच्छिन्नत्वं नाम हृदत्वावच्छिन्नत्वं विशिष्टान्तरविषयितायां नास्ति इति कृत्वा विशिष्टान्तरविषयिता पदेन श्लोकं पठामि न्यायोद्यानविहारी चारुहरिणं वेदान्तपुष्पुञ्जरं साङ्ख्याकाशविहङ्गमं सुतः न द्रोडावनिक्रीडनैः शृङ्गेरेस्थजगद्गुरुप्रियतमं श्रीरामलालाभिधं वाणीशा विदुषां प्रणोति परिषत्समानयत्यादरादिति महोदय अत्र अस्माकं जनार्दन हेगडे महोदयाः सन्ति तानपि संस्कृतसामरस्य त्रिवेणीसङ्गमनिदानं डॉक्टर जनार्दन हेगडे महोदय भारतीयविद्याविभूतिः इति उपाधिना सादरं सम्मानयति कामल वर्णा आगने समर्पितं पुनः अस्माभिः आगतं वर्तते। अस्मिन् दिवसे समग्र उडुपी पत्तने तत्र तत्र विद्वद्गोष्ठी प्रचलति वर्तते। भण्डारकेरे मठमध्ये राजाङ्गणमध्ये संस्कृतमहाविद्यालयमध्ये गीतामन्दिरमध्ये तत्र सर्वत्र गत्वा शुभाशंसनं कृत्वा पण्डितानां प्रोत्साहं कृत्वा गन्तव्यम् इति अस्माभिः अत्र आगतं वर्तते। अत्र कृष्णकुमार पाण्डे महोदयः सत्राध्यक्षः भूत्वा अत्र विषयस्य निरूपणं तत्र पेपर् प्रेसेण्टेशन् इत्यादि कुर्वन्ति। तेषां विशेषरूपेण शुभाशंसनं कृत्वा अत्र गोष्ठीमध्ये ये भागं वहन्ति ते सर्वे विषयसमर्पणपूर्वक श्रोतॄणां विशेषस्फूर्तिं ददातु इति आशास्य विदुषां किञ्चित् सम्भावनं सन्माननं कृत्वा वयं गच्छामः। अतः सर्वैः अपि सुखमेव मे स्यात् मनागपि दुःखं मा भूत् इत्येवं प्रार्थयन्ते। अतः तादृश दुःखलेश असम्भिन्नं सुखं नाम नित्योद्रुक्ति सुखं स्वरूपसुखं तावत् मोक्षे एव सम्भवति। तादृश स्वरूपानन्दस्य अनुभवः तावत् मोक्षे एव सम्भवति। यथोक्तं न मोक्षसदृशं किञ्चित् अधिकं वा सुखं क्वचित् इति। अतः तादृश मोक्षप्राप्त्यर्थम् अस्माभिः विशेषतः विष्णुप्रसादः नाम
यदा प्रसन्नः भवति तदा तादृशमोक्षप्राप्तिः भवति इति तावत् शास्त्रसम्मतम् इति ज्ञायते। परं तादृशविष्णुप्रसादः तत् विष्णुविषयकपरमभक्त्या सम्भवति इत्युक्तं। भक्तैव तुष्टिमभ्येति विष्णुर्नान्येन केनचित् इति। अतः अस्माभिः भक्त्या एव विष्णुप्रसादः भवति इति अतः एवं व्यासराजतीर्थैः अपि मध्वशास्त्रे यत् निरूपणावसरे मुक्तिः नैजसुखानुभूति अमला भक्तिश्च तत्साधनम् इति निरुपाधिकभक्तिः तावत् मोक्षं प्रति साधनम् इति तेन उदितमस्ति। अतः मुमुक्षुभिः सर्वदा संसारे तावत् ऐहिक सर्वान् भोगान् परित्यज्य सः नानाविधानि विष्णुप्रसादप्राप्त्यर्थं नानाविधानि किं साधनानि कर्तव्यानि एव भवन्ति। तेषु अन्यतमः भक्तिः इति ज्ञायते। अत्र सामान्यतः भक्तिः द्वेधा विभजितुं शक्यते। किमिति चेत् अपरोक्षज्ञानात् पूर्वम् अपरोक्षज्ञानात् उत्तरम् इति द्वेधा वक्तुं शक्यते। नाम अपरोक्षज्ञानात् पूर्वं नाम यत् वेदादिजन्यं ज्ञानम् अथवा पुराण आगमादिजन्यं यत् ज्ञानं तावत् तत् सामान्यतः भक्तिः इति उच्यते। यदा तु अपरोक्षज्ञानानन्तरं यादृशः यथोक्तं जयतीर्थैः प्रतिबन्धकसहस्रेणाप्यप्रतिबद्धप्रेमप्रवाहः भक्तिः इति तादृशभक्तिः तावत् अपरोक्षज्ञानानन्तरमेव सम्भवति इति अत्र विभागः अस्माभिः कर्तुं शक्यते। परं तादृशभक्तिसम्पादनार्थमपि अस्माभिः ज्ञानसम्पादनम् अवश्यं कर्तव्यं भवति। यदा तु ज्ञान उदयसत्त्वे सति भक्तिः तावत् जायते। श्रीमदाचार्यैः उदाकृतं यथोक्तं गौतमखिलेषु इति विनाज्ञानं कुतो भक्ति विना च तत् इति तयोः परस्पर अन्वयव्यतिरेक अनुविधायित्वं तावत् उक्तं भवति। नाम ज्ञानसत्त्वे तावत् भगवद्विषयकभक्तिः सम्भवति, तदभावे भक्तिः तावत् नाम साङ्केतिकमेव इति। परं तत्र किमिति चेत् कोऽपि विषयः नास्ति इत्येव तत्र ज्ञायते। अतः ज्ञानं तावत् वेद इतिहास पुराणादिभिः सम्पादनीया भवन्ति। अत्र पूर्वपक्षः किमिति चेत् ननु पूर्वोक्तदिशा यत् ईश्वरविषयकभक्तिः कर्तव्या इत्युक्तं, परं संसारार्णवे निमग्नस्य साधकस्य लौक्यप्रवादात् वा अथवा आगमादि अध्ययनेन किं ज्ञानप्राप्त्यनन्तरमपि कस्यचित् भक्तिः न जायते। अतः तत्प्रसादार्थं किं भक्तिः आवश्यकम्, अतः तत्प्राप्त्यर्थं ज्ञानस्य सम्पादनं तावत् आवश्यकम् इति यदुक्तं तन्न उपपद्यते इति। एवमेव साधकस्य तावत् संसारे तावत् वैषयिकमोहः सम्भवत्येव। अतः तादृश पूर्वं यत् स्नेहः तावत् भक्ति इति यदुक्तं तत् भगवती उदेतुं न शक्यते। प्राप्तोपि नाम संसारे निमग्नस्यापि साधकस्य ईश्वरविषयकः भक्तिः तावत् जायते इति चेत् तदपि जगद्वशीकरणार्थमेव, न तु तत् स्वाभाविकम् इति। अतः एतादृश ऐहिकसकलान् भोगान् परित्यज्य किं यत् साधनं तावदुक्तं तत्सर्वमपि अपुरुषार्थमेव भवति। अतः तादृश अपुरुषार्थे अर्थे साधकस्य प्रवृत्तिः न सम्भवति। अस्तु वा तथापि यत् किं निगदितभक्तिस्वरूपमस्ति नाम ईश्वरविषयकभक्तिः कर्तव्या इति तत्सर्वमपि अन्धपरम्परात् अवगतम्। अतः अस्मिन् विषये प्रमाणाभावात् तत्र विश्वासः अपि न सम्भवति। तस्मात् भक्तेः कर्तव्यत्वं यदुक्तं तन्न सम्भवति इति अत्र पूर्वपक्षः। उत्तर नाम सिद्धान्तस्तु विष्णुः तावत् सर्वस्यापि जगतः कर्ता संवारकः पालकश्च। अतः भगवती अनन्यनिमित्तप्रीतिः अस्माभिः सर्वदा कर्तव्या एव भवति। अस्मिन् विषये प्रमाणाभावात् विश्वासः नोपपद्यते इत्युक्तं, परं तदसत्। कुतः इति चेत् भगवद्गीतायां रामायणे भगवद्गीते इत्यादि अनेकेषु ग्रन्थेषु भक्तिस्वरूपवर्णनं कृतम् इति कृत्वा नाम स्पष्टतया तत् प्रतिपादितम्। एवं आचार्ये
महाभारततात्पर्यनिर्णये ग्रन्थे अपि माहात्म्यज्ञानपूर्वस्तु सुदृढो सर्वतोऽधिकः स्नेहो भक्तिरिति प्रोक्तः तया मुक्तिर्न चान्यता इति तस्य लक्षणम् उक्तं। तदेव सुधायां टीकाकृत्पादैः अपि उक्तं निरवधिक अनन्त अनवद्य कल्याणगुणत्वज्ञानपूर्वक स्वात्मात्मीयसमस्तवस्तुभ्यः अनेकगुणाधिकः अन्तराय सहस्रेणाप्यप्रतिबद्ध प्रेमप्रवाहः भक्तिः इति। नाम नारायणस्य माहात्म्यज्ञानं नाम सर्वेष्वागमेष्वपि नारायणस्य सर्वोत्तमत्वमेव प्रतिपादितं, तत्रैव तात्पर्यम् इति यः ज्ञात्वा तत्पूर्वक यः धार्ढ्यसम्बन्धः भगवती जायते, एवं अस्मिन् संसारे अनेक प्रतिबन्धकाः सम्भवन्त्येव, परं तम् अगणयन् यः परमात्मनि भक्तिः क्रियते तस्य तदेव भक्तिः इत्युच्यते इति उक्तं। भागवते तु श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् इति आचार्यैः अधुना उक्तं। तावत् भक्तिः तावत् एकमेव, तस्य वैविध्यं नास्ति इति। परं तत्सूचकानि धर्माणि श्रवणादीनि इति अस्माभिः ज्ञातुं शक्यते। श्रवणं नाम प्रथमतः गुरुमुखात् षट्शास्त्रादीनां श्रवणम्। एवं न तदपि न एकवारम्, अपि तु तस्य आवर्तनम् अस्माभिः कर्तव्यम्। आवर्त्यरसकृतोपदेशादित्यनेन सूत्रेणापि तदेव वर्णितं। यथा तुषविमोहार्थम् एकवारम् अवहननादिकं न असकृतवारं तावत् अवहरणादिकं यथा कर्तव्यं, तथा स्वात्मनि विद्यमान अज्ञानस्य निवारणार्थम् असकृतश्रवणादिकं कर्तव्यम्। देकर जैसे हम पूर्णोच्छेद देता है या कॉमा, इंग्लिश में जो कमा देता है उसकी जगह में एक सिंगल वर्टिकल लाइन यूज़ करते थे। और इसी के हिसाब से इन्होंने गुजरात में जो डूमा है वहाँ पे रहते थे। कभी गर्भगृह में भगवान जी का गर्भगृह में रहकर 6 महीने तक वहाँ पे भगवान जी का निरंतर सेवा में चलता है, और एक साथ साइमल्टेनियसली 6 ट्रांसक्राइबर उनके साथ रहते थे। तो यहाँ पे ये जो पुष्टि भक्ति है, पुष्टि भक्ति के जो ग्रोथ है, ये जो पुष्टि भक्ति मूवमेंट है, इसको और आगे बढ़ाने के लिए इनका अवदान है। इन्होंने पहले बोला है कि एक जो भक्त है, पुष्टि भक्त और मर्यादा भक्त और प्रवाही, इन तीनों के अंदर थोड़ा डिफरेंस है। तो प्रवाही कौन है? प्रवाही है जो जन्म मरण के चक्र से आवर्तन करते रहते हैं, ये है प्रवाही जीव। फिर उसके बाद आता है मर्यादा जीव। मर्यादा जीव कौन है? मर्यादा जीव हम कह सकते हैं जो ज्ञान मार्गी, जो ट्रेडिशनल स्क्रिप्चरल नॉलेज को फॉलो करते हैं और उसके हिसाब से मोक्ष का कामना करते हैं और निर्गुण अक्षर ब्रह्म को प्राप्त करते हैं, वो मर्यादा मार्गी है। और इससे भी ऊपर में जो है एक भक्त, जो निर्गुण भक्ति मार्ग या पुष्टि मार्ग कहते हैं, वो है पुष्टि भक्त। इसका उदाहरण हम देख सकते हैं ब्रज के गोपियोगण। तो इन्होंने बोला है कि ये भक्ति का जो जितने सारे स्टेज है, इसमें पहले आता है प्रेम, फिर उसके बाद आता है आसक्ति और अटैचमेंट, फिर उसके बाद आता है व्यसन यानी ऑब्सेशन, फिर इसके बाद जो अवस्था आता है वो है सर्वात्म भाव या निरोध अवस्था। ये वल्लभाचार्य जी का संप्रदाय में पुरुषोत्तमाचार्य जी का एक बहुत एक एसेंशियल जो इम्पोर्टेंस है, ये है कि निरोध जो ये टर्म है, इसको पतंजलि योग की तरह ये नेगेटिव सेंस में नहीं लिया गया है। इसमें बोला गया है साइमल्टेनियसली एक डिटैचमेंट टू मेटेरियल वर्ल्ड एंड द सेम टाइम अटैचमेंट टू भगवान श्री कृष्ण। तो उन्होंने जितने सारे ये कमेंट्री लिखा है उसमें जमुनाष्टक को लेकर पुष्टि प्रवाह, मर्यादा विवेक, यहाँ पे सारे के सारे ग्रंथ में लिखा हुआ है कि एक पुष्टि भक्त जो है उसको पहले से ही भगवान अंगीकार कर लिया है। तो इसके लिए उनको क्या करना चाहिए? पहले निस्वार्थ भाव से उनको तनुवित्तजा सेवा करना चाहिए, और ये तनुवित्तजा सेवा जब सिद्ध हो जाता है तब आता है मानसी सेवा। तो ये मानसी सेवा जो है, इसीलिए इन्होंने ग्रंथ में लिखा है, सिद्धांत मुक्तावली का जो भाष्य है वल्लभाचार्य जी का, उन्होंने लिखा है कि कृष्ण सेवा सदा कार्या मनसी सा परामताः। इसका अर्थ है कि जो तनुवित्तजा सेवा है उससे भी अधिक है मानसी सेवा। तो इसीलिए उन्होंने बोला है कि इसके बाद जो आता है ये सर्वात्म भाव की अवस्था है, पुष्टि भक्ति मार्ग में अल्टीमेट है, जहाँ पे देखता है कि ब्रह्म ही सब हो रहा है और सब में भगवान है। और इसीलिए हम श्रीधर स्वामी का भी देखते हैं, उन्होंने इनको ही एकांत भक्ति कहलाता है। तो इन्होंने जितने सारे ग्रंथ लिखा हुआ है और
अभी जो पूज्यपाद श्याम मनोहर गोस्वामी जी जो मुंबई में रहते हैं, उन्होंने यथार्थी कहते हैं कि पुरुषोत्तमाचार्य जी का जो ये अवदान है, इसके हम सबसे बड़ा प्रमाण मिलता है कि वल्लभाचार्य जी का ग्रंथ का जो प्रमाण ये मिलता है, जिस ग्रंथ के ऊपर पुरुषोत्तमाचार्य जी का कोई टीका उपलब्ध नहीं है, वो वल्लभाचार्य जी का द्वारा रचित नहीं है। इतना बड़ा जो ये कथन है, इससे हम कह सकते हैं कि पुरुषोत्तमाचार्य जी जो वल्लभाचार्य ट्रेडिशन को या पुष्टि भक्ति मूवमेंट को और भी आगे ले जाने के लिए कितना प्रयास किया है। और इनका जो शिष्य था, डिसेपल था, उसमें हम कह सकते हैं कि जो घासी टोला काशी में रहते हैं, महिधर संप्रदाय में जो शुक्ल यजुर्वेद का जो है वो है बेनिदत्त तर्क पंचरत्न भट्टाचार्य जी, जो बंगाल में जो ट्रैवल कर रहा था, तब उन्होंने वहाँ पे जो नब्बे नुयायिक गौर बंग प्रदेश में जो नब्बे नुयायिक थे, उन्होंने उनको ये तर्क पंचरन रत्न भट्टाचार्य जी उपाधि दिया था। तो पुरुषोत्तमाचार्य जी का एक गुरु के ऊपर एक शिष्य का कितना बड़ा श्रद्धा या कितना बड़ा उनका गुरु भेंट, इससे एक पता चलता है। अभी भी ये वाराणसी के सरस्वती भवन में एक लेटर है, वहाँ पे भी ये मिलता है, जहाँ पे ये बेनिदत्त भट्टाचार्य जी उन्होंने लिखा है, मतलब पुरुषोत्तमाचार्य जी को लिखा है कि हाँ, उन्होंने लिखा है कि श्री ज्ञानावतारणम गुरुवर श्री पुरुषोत्तम गोस्वामी नाम चरणेषु वेनिदत्तस्य कोटिशाह प्रणतया। और भी उनके एक जो नोटेबल एक डिसाइपल है, वो है तुलजराम भट्ट। तो ये तुलजराम भट्ट ही है जिन्होंने ये गुजरात में रहते थे और उन्होंने ये उत्सव प्रतान ग्रंथ लिखा था। तो ये उत्सव प्रतान में पुष्टि मार्गीय संप्रदाय में जितने सारे व्रतोत्सव, जितने सारे उत्सव के बारे में बोला गया है, इसके ऊपर लिखा हुआ है। और ये उत्सव प्रदान ही पुरुषोत्तमाचार्य जी का जो उत्सव निर्णय ग्रंथ है, उसके ऊपर ही पूरा डिटेल्स एनालिसिस है। तो ये पुरुषोत्तमाचार्य जी और भी बहुत सारे ग्रंथ लिखे हैं, जैसे द्रव्य शुद्धि लिखा है। और पुष्टि भक्ति संप्रदाय में गीता, भगवत गीता के ऊपर फुल टीका दोनों ही उपलब्ध है। एक श्री वल्लभ का है और दूसरा है पुरुषोत्तमाचार्य जी का। ये फुल टीका उपलब्ध है, लेकिन सिर्फ इनका गुजराती अनुवाद जो नानूलाल भट्ट जी ने किया, नानूलाल गांधी जी ने किया है, और उसके बाद वासुदेव कृष्ण चतुर्वेदी जी जिन्होंने ब्रज भाषा और हिंदी मिलाकर इन्होंने किया है, हम इसमें देख सकते हैं। और एक बात, ये बात बोल के मैं मेरा बात ये समाप्त करना चाहता हूँ कि जैसे न्याय विंशति तत्वों को लेकर न्याय विंशति ग्रंथ जो श्री वेदांत देशिका को लिखा गया था, लेकिन बाद में पुष्टि भक्ति संप्रदाय या जो सेकेंडरी लिटरेचर से मिला गया था, उनसे कहना था कि ये वल्लभाचार्य जी का ये रिटन बाय वल्लभाचार्य जी है। लेकिन अभी पुष्टि भक्ति संप्रदाय में जो षडस्पड़ी में अवस्थान करते हैं मेरा गुरुजी श्री शरद गोस्वामी जी और श्याम मनोहर गोस्वामी जी, उनका ये कहना है कि ये एक मिस इंटरप्रिटेशन है, क्योंकि ये वेदांत देशिका ग्रंथ है न्याय विंशति, और न्याय विंशति की ग्रंथ के ऊपर जो वल्लभाचार्य जी का जो कनिष्ठ पुत्र विठलनाथ प्रभुचरण, उन्होंने न्याय विंशति विवरण करके एक ग्रंथ लिखा है। उसके ऊपर ही पुरुषोत्तमाचार्य जी ने न्यासादेश विवरण करके ग्रंथ लिखा है, जो सिर्फ भगवद गीता का सर्वधर्मन परित्याज्य मामेकम शरणम व्रज, इस श्लोक का एनालिसिस है। और एक बात जो हम देख सकते कि भक्ति कितने अल्टीमेट जगह में जाता है, इसका एक प्रमाण मिलता है। जो बात बोल के मैं मेरा वचन समाप्त करूंगा, वो है उन्होंने कह रहा है कि सर्वदा सर्वभावेना भजनीय ब्रजाधिपः सस्यामेव धर्मो ही नन्य क्वापि कदाचनः। तो इसीलिए वल्लभ मध्व वल्लभ महाप्रभु जगतगुरु श्री वल्लभाचार्य, श्री वल्लभ, हाँ, जगतगुरु श्रीमद वल्लभाचार्य महाप्रभु। अल कस्य वल्लभः श्रियः कस्याः वल्लभः कस्य मध्व वल्लभो वा वल्लभ मध्व किधर से आया? अच्छा, वल्लभा जो मूल वल्लभ पंच का मूल क्या है? अच्छा, मध्वा ना नो, ये विष्णु स्वामी संप्रदाय जो है, रुद्र संप्रदाय, वैष्णव चतुर्थ संप्रदाय में जो एक है पद्म पुराण में जिसका उल्लेख है, पुरुषोत्तम वैष्णव आम पुरुषोत्तमाचार्य मध्व वल्लभ शिष्य, हाँ, वल्लभ शिष्य, वल्लभस्तु कस्य शिष्य? वल्लभाचार्य शैवस्य इत्युक्तं खलु भवतैव
भवतु भक्तिमार्गः अत्र प्रसक्तिः पुष्टिरिति किमर्थं पुष्टि का अर्थ ये जो ये क्यों नाम बदल क्यों भक्ति का नाम पुष्टि थी नाम बदल क्या है कारण क्या है क्योंकि कौन कैसे ये पुष्टि ये अर्थ लिया है भागवत पुराण से जहाँ पे बोला गया है पोषणम तद अनुग्रहम ये यहाँ से ये पुष्टि अर्थ लिया है जो भक्तिश्च भजनम भक्तस्य कर्म इदानीं भक्तकर्मस्य चिन्तनं भवति न तु भगवत्कर्मस्य पोषणं तु भगवतेव क्रियते सृष्टिरक्षा स्थितिः इत्यादिषु